यज्ञः समे ददातु प्रजां पशून् पुष्टिञ्जसः यज्ञश्च मे भूयात् अग्निर्द्विहोता सभर्ता समे ददातु प्रजां पशून् पुष्टिञ्जसः भर्ता च मे भूयात् पृथिवी त्रिहोता सप्रतिष्ठा समे ददातु प्रजां पशून् पुष्टिञ्जसः प्रतिष्ठा च मे भूयात् अन्तरिक्षं च दुरुहोता सविष्ठाः समे ददातु प्रजां पशून् पुष्टिञ्जसः विष्ठाश्च मे भूयात् वायुः पञ्चहोता स प्राणः समे ददातु प्रजां पशून् पुष्टिञ्जसः प्राणश्च मे भूयात् चन्द्रमा षड्भोता स ऋतून् कल्पयाति समे ददातु प्रजां पशून् पुष्टिञ्जसः ऋतवश्च मे कल्पन्ताम् अन्नगो सप्तहोता स प्राणस्य प्राणः समे ददातु प्रजां पशून् पुष्टिञ्जसः प्राणस्य च मे प्राणो भूयात् यौरष्टहोता सो नाधृष्यः समे ददातु प्रजां पशून् पुष्टिञ्जसः अनाधृष्यश्च भूयासम् आदित्यो नवहोता स तेजस्वी समे ददातु प्रजां पशून् पुष्टिञ्जसः तेजस्वी च भूयासम् प्रजापतिर्दशहोता स इदगो सर्वम् समे ददातु प्रजां पशून् पुष्टिञ्जसः सर्वं च मे भूयात् वसन्ते नर्तुना देवाः वसवस्त्रिवृताः स्तुतं रथन्तरेण तेजसा हविरिन्द्रे वयो दधुः ग्रीष्मेण देवा ऋतुना रुद्राः पञ्चदशे स्तुतं बृहता यशसा बलम् हविरिन्द्रे वयो दधुः वर्षाभिरुतुनादित्याः स्तोमे सप्तदशे स्तुतम् वैरूपेण विशौचसा हविरिन्द्रे वयो दधुः शारदे नर्तुना देवाः एकविगुंशरुभवस्तुतम् वैराजेन श्रिया श्रियम् हविरिन्द्रे वयो दधुः हेमन्ते नर्तुना देवाः मरुतस्तृणवे स्तुतम् बलेन शक्वरीः सह हविरिन्द्रे वयो दधुः शैशिरे नर्तुना देवाः त्रयस्त्रिगुंशे मृदग्स्तुतम् सत्येन रेवतीः क्षत्रम् हविरिन्द्रे वयो दधुः शतमानम् भवति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति हरिः ॐ Thank you.
Oh.